ओम श्री गुरुभ्यो नमः। हरि ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्न पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृत्युव्यक्तिधन्यम् दुग्धां बोधेर्मध्यभाजि त्रिकूटे क्रीडन् शैले यूथपोयं वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां पुत्रनोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तस्वरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानाम् त्वत्सेवाया वैभवात् दुर्निरोधम् युध्यन्तं तौ वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाव्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्त्युव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सुन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्दैनाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूपुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्ण्यं व्यदाढीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य दीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्तैनन्तेन सार्धं गतस्त्वं धिष्णौ विष्णो पाहि वातालयीश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्ति स्वदितरदेवतां शजानाम्
शापेन प्रथित जरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरपणेन धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवती दानवैसुरौखे मन्थानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्तौ विनिहितवान् पयःपयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथौ धौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजत्वं भुजगमुखे करोऽसुरारीं क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनु कठोरपृष्ठाम् वज्रातिस्थिरतर कार्पणेन विष्णो विस्तारात् परितगतलक्षयोजनेन अम्भोधे कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्वद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न बिभृधस्तान् उद्दामभ्रमण जवोन्मद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरशादय प्रमोदात् उद्भ्रान्तानुगुरुपात पुष्पवर्षाः दैत्यौघे भुजगमुखा नीलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहा प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्रम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्। इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मारावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद् उत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलं पुरस्तात् जलधेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्नमिपौपभस्प्रियार्थम् विमथत्सुसुरासुरेषु जाता सुरभिस्ता मृषिशून्यधास्त्रिधामन् हयरत्नमभूदथे भरत्नम् दुतरुश्चाप्सरसुरेषु तानि जगदीश भवत्परा तदानीं
कमनीया कमला बभूव देवी अमलमवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारी शकलो प्रहिताभिषेचनीयैः ऋषयस्तं श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेक जलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्बभूषन् वरनस्त्रजमात्तभृङ्गनादां दधति सा कुचकुम्भमन्दयानां पदशिञ्चितमञ्जुनूपुरा त्वं कलितौ व्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममोनिथैनां भुवनानां जननीमनन्यधाभां त्वदुरो विलसत्तदीक्षण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणीनिरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटात् उत्पत्तिवर्णनं लक्ष्मी स्वयंवर वर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयम् एकोनत्रिंशत्तमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्थिरोदधित देव भवप्रभावात् उद्यस्तयुद्धकलहादितिजा बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशान् अवियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपिषु विश्वसितानतानि मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहत्वमिति ब्रुवाणा पंक्तिप्रभेद विनिवेशित देवदैत्याः लीला विलास गतिभिः समदासुदान्ताम् अस्मास्वियं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशको निजरूपमेत्य
स्वर्भानुमर्धपरिपीतसुधाव्यलावी त्वत्तः सुधाहरणयोग्यफलं परेषु तत्त्वागते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथमूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासि त्वङ्कालने निमथमालिमुखान् जगन्थ शक्रो जघान बलिजम्भबलान् सपाकान् शुष्कार्द्रदुष्करबधेन मुचौ चलूने फेनेन नारदगिरान्यरुणोरणन्त्वम् योषा बपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महिषः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतं त्वमथोतिरोधा आरामसि मणिचकन्दुकघातलीलालोलायमान नयनाङ्कमणिं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनोभूवेगादनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमभवात निकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रिंशत्तमं दशकं वामनावतारवर्णनम् चक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः प्रतुवर्तितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीं चक्रे वशे सतपचक्रमुखादभीतः पुत्रार्थिदर्शनवशादतिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्या बधौ तैनीनमतिरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्च तां ह्यभवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वञ्जलिं जय जयेति नुत पृथिव्यां त्वं तत्क्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाचिनाक्ष वलयादिभिरर्च्यमानः देदीप्यमान बपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रपिताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राप् व्याबृण्वतेव धरणी चलयन्नयासीः छत्रं परोष्मतिरनार्थमिवादधानः
दण्डं च दानवजनेष्विव सन्निधातुं तान्नर्मदोत्तरतटे हयमेधशालाम् आसीदुषित्वैरुचा तव रुद्धनेत्रैः भाष्वान् किमेष दहनोऽनुसनत्कुमारः योगी नुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भिकुभिर्महताभिभूतैः त्वं रम्यरूपमसुरकुलकावृताङ्गः भक्त्या समेत्य सुकृतिपरिणिज्य पादौ तत्तो यमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतो तु ततितन्दितिजोऽपि लेभे यत्ते पदम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वं विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् 31तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहाप्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनियो वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुखाकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह याचसे बालिशस्त्वं सर्वां भूमिं वृणुकिममुनेत्यालपत्वां सधृत्यन् यस्मादर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपबाधान् बन्धं च सा भगमदतदर्वोऽपि गाढोपशान्त्यै पादत्रय्याय दिनमुदितो विष्टपैनापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमित्युव्यक्तमेवाबभाजे याचत्येव यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि सप्रार्पयत्तोयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् यातन्वाने मुमुचुऋषयः सामरा पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरभृदधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ पुण्डितो यैरसिचदपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुनृते खेचरैरुत्सवेऽस्मिन्
धीरीनिघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्रार्जिता स्मः किमुबो युद्धैरिति बलिगिरातीथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् तर्पच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुत्रिदिव विजयी वासवत्वं च पश्चात् मत्स्यायुज्यं भज च पुनरित्यन्वभिन्ना बलिं तं विप्रैः सन्तानितमखबर पाहि वातालैष इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं 32तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तो व्यदकाण्डकल्पे निद्रन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्सकिलमत्स्यरूपम् सत्यव्रतस्य द्रमिलार्धिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ स्वञ्ज्वलिताकृतिस्त्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तं जले त्वां चकितौ विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापिं सरश्चानशिषे विभो त्वं योगप्रभावद्भवदाग्नयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्न यासीः प्राप्ते त्वदुक्ते हनिबाडिधारा परिप्लुते भूमितले मुनीन्द्र सप्तर्षिभिः सार्धमपारवारीणि उद्घूर्णमानश्चरणैययौ त्वाम् धरं त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते त्वत्कम्पकम्पेषु च तेषु भूयः त्वमम्बुधेरा विरभूर्महीयान् झषाकृतियोजनलक्षदीर्घां दधानमुच्चैस्तरते जसन्त्वां निरीक्ष्य तुष्टा मुनयस्तदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृपरेण तेन ज्ञानं परञ्चोपदिशन्नचारी कल्पावधौ सप्तमुनीन् पुरोगत प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यं मनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः
स्वत्तुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये पीतहृदे ददानः प्रभञ्जनागारपति प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।